नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। शुभत्वं दत्त्वा पृथिवीं प्रत्यागत्य प्रत्यागमने शुभांशु शुक्ला संघाङ्गाः च स्प्लैश्डौन् कैलिफोर्निया स्थाने जातमस्ति। रिकवरी शिप् उपयुज्य पेडकं करस्थानं प्रति आनीय विदग्ध संघः। निमिषप्रियायै तात्कालिक आश्वासः मृत्युदण्डं निवारितुं यत्नं सजीवमासीत्। विधिप्रस्तावं दीर्घितमस्ति। निदेशग्रहणम् अनुकूलफलं प्राप्तमिति विदेशकार्यमन्त्रालयम्। कोच्चिदेशे राजस्थान रजिस्ट्रेशन कंटेनर अधिकृतपक्षात् न्यायबन्धने स्यकरोत्। एटीएम चोराणां भवति कंटेनर इति सन्देहः। पलायित एकेन साकं जनत्रयं रक्षिपुरुषबन्धने। क्षेमनिवृत्तिवेतन संबंधी धनसमर्पण कार्ये केरलस्थ प्रशासन सुविधा प्रतिरोधे पतिता। गतवर्षपरिधौ केवलं सर्वकार सहकारी पक्षात् ऋणधनमिव 30,400,500 कोटि रूप्यकाणि स्वीकृताः। ततः 65,500 कोटि रूप्यकाणि एतावता न प्रत्यर्पितवन्तः। वार्ताः विस्तरेण। भारतस्य स्वीय ब्रह्मोस् विक्षेपणीम् अन्विष्य विश्वराष्ट्राणि युद्धकाले भारतस्य शक्तिं ख्यापितवन्तः ब्रह्मोस् विक्षेपिण्यः इति ज्ञात्वा एव 50 पर्यन्तं राष्ट्राणि भारतेन साकं विक्षेपणीविषये ज्ञातुं सम्पर्कम् अकरोत् इति रक्षामन्त्रिप्रवरः राजनाथ सिंह व्यक्तीकरोत्। पाकिस्तानस्य वानवीथयः प्रकाशमानं कृताः ब्रह्मोस् क्षेपण्यः। रावल्पिण्डी नूर्खान् व्योमपतनस्य व्योमवीथीन् नाशिताः क्षेपण्यः। DRDO संस्थया विनिर्मित ब्रह्मोस् क्षेपण्यः क्रेतुं लोकराष्ट्राणां प्रयत्नः प्रचलति अधुना। 22,230.75 कोटि डॉलर मूल्ययुक्ताः ब्रह्मोस् क्षेपण्याः फिलिपीन्स् क्रीणात्। वियट्नाम्, इण्डोनेष्या, मलेष्या राष्ट्राणि ब्रह्मोस् क्षेपण्यः क्रेतुं ताल्पर्यं प्रकटितवन्तः। पश्चात् 15 राष्ट्राणि ब्रह्मोस् क्रेतुं भारतं सम्पर्कम् अकुर्वन्निति केन्द्ररक्षामन्त्री राजनाथ सिंह व्यक्तयत्। ऑपरेशन् सिन्दूरे क्षेपणीनां शक्तिप्रकटनात् परमस्ति लोकराष्ट्राणां प्रयत्नः। तटसागरव्योमादि मार्गत्रयैः विक्षेपणाय संसिद्धं सूपर्सोनिक् क्रूयिस् विक्षेपणी ब्रह्मोस् ध्वनिवेगात् 3 वारम् अधिकप्रवेगे सञ्चरति। अस्याः संहारसामर्थ्यं विविधविक्षेपणसाध्यताः च ब्रह्मोस् प्रियङ्करयति। शस्त्रनिर्माणे अतिवेगम् आत्मनिर्भरता प्रापणाय ब्रह्मोस् क्षेपण्यः साहाय्यकरं भवति। वार्तादलं जनम्। किं परीक्षा फलांशे केरल सर्वकाराय सर्वोच्च न्यायालयस्य सूचिकापत्रं। सर्वकारः मतं स्पष्टीकरणीयमिति न्यायालयद्वारा असूचयत्। केरलपक्षात् याचिकापत्रं समर्पयिष्यति वा इति सर्वोच्च न्यायालयात् अपृच्छत्। विषयसम्बन्धी निर्धारणायै दिनाङ्कपरिवर्तनम् अकुर्वन् न्यायालयात् अधिकृताः। निमिषप्रियायै तात्कालिक आश्वासः मृत्युदण्डं निवारितुं यत्नं सजीवमासीत्। विधिप्रस्तावं दीर्घितमस्ति। निदेशग्रहणम् अनुकूलफलं प्राप्तमिति विदेशकार्यमन्त्रालयम्। नरेन्द्रमोदीवर्याय तथा अमितशावर्याय च नन्दिप्रस्तावं कृत्वा यमनस्थ मानवस्नेही सामुवेल् जरोम्। कालडिस् संस्कृत विश्वविद्यालयस्य वामपक्ष छात्रसमितेः प्रतिषेधाचरणं प्रतिरुध्य विश्वविद्यालयाधिकृताः। प्रतिषेधाचरणस्य पृष्ठभूमौ बाह्यशक्तयः सन्ति इति आक्षेपः। संस्कृतविश्वविद्यालयस्य प्राङ्गणे वर्तितछात्रागारे बहिस्ताद् आगत्य वासं कुर्वन्ति इति च विश्वविद्यालयस्य सूचनाफलकद्वारा अधिकृताः सूचयन्ति। क्षेमनिवृत्तिवेतन संबंधी धनसमर्पण कार्ये केरलस्थ प्रशासन सुविधा प्रतिरोधे पतिता। गतवर्षपरिधौ केवलं सर्वकार सहकारी पक्षात् ऋणधनमिव 30,400,500 कोटि रूप्यकाणि स्वीकृताः। ततः 65,500 कोटि रूप्यकाणि एतावता न प्रत्यर्पितवन्तः।
केरलस्य मन्दिरपरिपालनसमितेः नेतृत्वे रामायणमासाचरणस्य राज्यतल उद्घाटनं चिन्मया मिशन केरला हेड स्वामी विविक्तानन्द सरस्वती निर्वहितवान्। गुरुपूजा एव काले अस्मिन् मुख्यचर्चा। श्रीरामं रामायणं च स्वाध्यायं करोति चेत् गुरुत्वम् अवगच्छति, संस्कृतिं प्राप्नोति इति स्वामी अवदत्। तात्कालिकरीत्या विश्वविद्यालयस्य उपकुलपतिपदनियुक्तिकरणे पुनः याचिकापत्रं समर्पितुं राजभवन्। शीर्षन्यायालयस्य विधिप्रस्तावे भवते राजभवन् पक्षात् हताशा। विधिप्रस्तावे इतोपि स्पष्टता निमित्तं सर्वोच्चन्यायालयं प्रति आवेदनपत्रं समर्पयिष्यति इति राजभवनसम्बन्धि सूचनांशान् निवेदयति। राज्यपालस्य निर्णयः विषयसम्बन्धि विदग्ध उपदेशात् पश्चात् भवति। आतङ्कताकारणेन शान्तिरहितं भवति सामान्यतया पाकिस्तानराष्ट्रं, किन्तु काले अस्मिन् तत्र अवतरितं रामायणं सामाजिकमाध्यमे कुतूहलतां प्रददाति। नित्यनवीनतां दत्त्वा रामायणम् अवतरति तत्रत्य नाट्यकलाकाराः। कराची केन्द्रीकृत्य प्रवर्तिता मौज थियेटर् ग्रूप् एव रामायण अवतरणस्य पृष्ठभूमिकायां। वार्तांशान् प्रति कराची केन्द्रीकृत्य प्रवर्तयन् मौज थियेटर् ग्रूप् भवति रामायणम् अवतरत्। आधुनिकसाङ्केतिकविद्यायाः इतिहासं चैतन्ययुक्तम् अकरोत् नाटकसङ्घम्। AI साङ्केतिकविद्यायाः उपयोगं सामूहिकमाध्यमानि चर्चयन्ति। नाटकाय प्राप्नुवन् स्वागतीकरणम् आत्मविश्वासं वर्धयति निर्देशकः योगेश करीरा अवदत्। हैन्दवादि न्यूनपक्षान् विरुध्य अत्याचाराणि प्रचलन् साहचर्ये रामायणम् अवतरणाय स्थैर्यं प्रकटयन् कलाकारान् प्रशंसयति लोकाः। प्रतिकूलसाहचर्ये स्वीय पैतृकं संरक्षयति सन्देशं प्रसरति पाकिस्तानीय हिन्दू समूहं। पाकिस्ताने केवलं सार्धैकशतमानं हैन्दवाः अवशिष्यन्ते। राष्ट्रान्तरीयदलं जनम्। मुम्बै अहमदाबाद बुलेट् रेलयानस्य पदभागनिर्मितिः प्रगतिपथि भवति। बान्द्राकुर्ला निवासरचनायाः सुरङ्गस्य प्रथमस्तरनिर्मितीकरणं 2.7 किलोमीटर् परिधौ पूर्णं जातमस्ति। जापनीस् तन्त्रविद्यम् उपयुज्य निर्मिता मुम्बै अहमदाबाद बुलेट् रेल् कोरिडोर् परियोजना आराष्ट्रम् अन्येकं यन्त्रविस्मयं भवति इत्यत्र नास्ति सन्देहः। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।